श्री रामाय नमः। आज आप दिव्य राम हृदय स्तोत्र का श्रवण करने वाले हैं। यह एक बहुत ही शक्तिशाली स्तोत्र है। इस स्तोत्र के पाठ और श्रवण से श्री हरि की कृपा प्राप्त होती है। समस्त प्रकार की नकारात्मक ऊर्जा का नाश होता है। रोग, दोष और शोक सभी समाप्त हो जाते हैं। शत्रु पर विजय प्राप्त होती है। हर तरह के संकट और विघ्न बाधाओं से छुटकारा मिल जाता है। हर दिशा से, हर कोण से हमारे घर, परिवार और शरीर की रक्षा होती है। चलिए अब सुनते हैं दिव्य राम हृदय स्तोत्र। हृदयं श्रीमहादेव उवाच ततो रामः स्वयं प्राह हनुमन्तमुपस्थितं शृणु तत्त्वं प्रवक्ष्यामि यात्मानात्मपरात्मनाम् आकाशस्य यया भेदा त्रिविधो दृश्यते महान् जलाशये महाकाशस्तदवच्छिन्नैव हि प्रतिबिम्बाख्यमपरं दृश्यते त्रिविधं नभः बुद्धयवच्छिन्न चैतन्यमेकं पूर्णमथा परम् आभासत्वपरं बिम्ब भूतमेवं त्रिधा चितिः साभासबुद्धः कर्तृत्वमविच्छिन्नो विकारिणी साक्षिण्यारोप्यते भ्रान्त्या जीवत्वं च तथा बुधैः आभासस्तु मृषा बुद्धिरविद्या कार्यमुच्यते अविच्छिन्नं तु तद्ब्रह्म विच्छेदस्तु विकल्पितः अविच्छिन्नस्य पूर्णेन एकत्वं प्रतिपाद्यते तत्त्वमस्यादिवाक्यैश्च साभासस्यायमस्तथा ऐक्यज्ञानं यदोत्पन्नं महावाक्येन चात्मनोः तदा विद्या स्वकार्यैश्च नश्यत्येव न संशयः एतद्विज्ञाय मदभक्तो मदभावायोपपद्यते मदभक्तिविमुखानां हि शास्त्रगर्ते सुमुह्यता न ज्ञानं न च मोक्षः स्यात् तेषां जन्म शतैरपि इदं रहस्यं हृदयं ममात्मनो मयैव साक्षात् कथितं तवानघ मद्भक्तिहीनाय सठाय न त्वया दातव्यमैन्द्रादपि राज्यतोऽधिकम् इति श्रीमध्यात्मरामायणे रामहृदयं सम्पूर्णम्। श्रीमहादेव उवाच ततो रामः स्वयं प्राह हनुमन्तमुपस्थितं शृणु तत्त्वं प्रवक्ष्यामि यात्मानात्मपरात्मनाम् आकाशस्य यया भेदस्त्रिविधो दृश्यते महाजलाशये महाकाशस्तदवच्छिन्नैव हि प्रतिबिम्बाख्यमपरं दृश्यते त्रिविधं नभः बुद्धयवच्छिन्न चैतन्यमेकं पूर्णमथा परम् आभासस्त्वपरं बिम्ब भूतमेवं त्रिधा चितिः साभासबुद्धः कर्तृत्वमविच्छिन्ने विकारिणी साक्षिण्यारोप्यते भ्रान्त्या जीवत्वं च तथा बुधैः आभासस्तु मृषा बुद्धिरविद्या कार्यमुच्यते अविच्छिन्नं तु तद्ब्रह्म विच्छेदस्तु विकल्पितः अविच्छिन्नस्य पूर्णेन एकत्वं प्रतिपाद्यते तत्त्वमस्यादिवाक्यैश्च साभासस्यायमस्तथा ऐक्यज्ञानं यदोत्पन्नं महावाक्येन चात्मनोः तदा विद्या स्वकार्यैश्च नश्यत्येव न संशयः एतद्विज्ञाय मदभक्तो मदभावायोपपद्यते मदभक्तिविमुखानां हि शास्त्रगर्ते सुमुह्यताम् न ज्ञानं न च मोक्षः स्यात् तेषां जन्म शतैरपि इदं रहस्यं हृदयं ममात्मनो मयैव साक्षात् कथितं तवानघ
नघ मदभक्तिहीनाय सठाय न त्वया दातव्यमैन्द्रादपि राज्यतोऽधिकम् इति श्रीमध्यात्मरामायणे रामहृदयं सम्पूर्णम्। रामहृदयं श्रीमहादेव उवाच ततो रामः स्वयं प्राह हनुमन्तमुपस्थितं शृणु तत्त्वं प्रवक्ष्यामि ह्यात्मानात्मपरात्मनाम् आकाशस्य यया भेदा त्रिविधो दृश्यते महान् जलाशये महाकाशस्तदवच्छिन्न एव हि प्रतिबिम्बाख्यमपरं दृश्यते त्रिविधं नभः बुद्ध्यवच्छिन्न चैतन्यमेकं पूर्णमथा परम् आभासत्वपरं बिम्ब भूतमेवं त्रिधा चितिः साभासबुद्धः कर्तृत्वमविच्छिन्नो विकारिणी साक्षिण्यारोप्यते भ्रान्त्या जीवत्वं च तथा बुधैः आभासस्तु मृषा बुद्धिरविद्या कार्यमुच्यते अविच्छिन्नं तु तद्ब्रह्म विच्छेदस्तु विकल्पितः अविच्छिन्नस्य पूर्णेन एकत्वं प्रतिपाद्यते तत्त्वमस्यादिवाक्यैश्च साभासस्यायमस्तथा ऐक्यज्ञानं यदोत्पन्नं महावाक्येन चात्मनोः तदा विद्या स्वकार्यैश्च नश्यत्येव न संशयः एतद्विज्ञाय मदभक्तो मदभावायोपपद्यते मदभक्तिविमुखानां हि शास्त्रगर्तेषु मुह्यता न ज्ञानं न च मोक्षः स्यात् तेषां जन्म शतैरपि इदं रहस्यं हृदयं ममात्मनो मयैव साक्षात् कथितं तवानघ मदभक्तिहीनाय सठाय न त्वया दातव्यमैन्द्रादपि राज्यतोऽधिकम् इति श्रीमध्यात्मरामायणे रामहृदयं सम्पूर्णम्। श्रीमहादेव उवाच ततो रामः स्वयं प्राह हनुमन्तमुपस्थितं शृणु तत्त्वं प्रवक्ष्यामि ह्यात्मानात्मपरात्मनाम् आकाशस्य यया भेदस्त्रिविधो दृश्यते महाजलाशये महाकाशस्तदवच्छिन्न एव हि प्रतिबिम्बाख्यमपरं दृश्यते त्रिविधं नभः बुद्ध्यवच्छिन्न चैतन्यमेकं पूर्णमथा परम् आभासस्त्वपरं बिम्ब भूतमेवं त्रिधा चितिः साभासबुद्धः कर्तृत्वमविच्छिन्ने विकारिणी साक्षिण्यारोप्यते भ्रान्त्या जीवत्वं च तथा बुधैः आभासस्तु मृषा बुद्धिरविद्या कार्यमुच्यते अविच्छिन्नं तु तद्ब्रह्म विच्छेदस्तु विकल्पितः अविच्छिन्नस्य पूर्णेन एकत्वं प्रतिपाद्यते तत्त्वमस्यादिवाक्यैश्च साभासस्यायमस्तथा ऐक्यज्ञानं यदोत्पन्नं महावाक्येन चात्मनोः तदा विद्या स्वकार्यैश्च नश्यत्येव न संशयः एतद्विज्ञाय मदभक्तो मदभावायोपपद्यते मदभक्तिविमुखानां हि शास्त्रगर्तेषु मुह्यतां न ज्ञानं न च मोक्षः स्यात् तेषां जन्म शतैरपि इदं रहस्यं हृदयं ममात्मनो मयैव साक्षात् कथितं तवानघ मदभक्तिहीनाय सठाय न त्वया दातव्यमैन्द्रादपि राज्यतोऽधिकम् इति श्रीमध्यात्मरामायणे रामहृदयं सम्पूर्णम्। रामहृदयं श्रीमहादेव उवाच ततो रामः स्वयं प्राह हनुमन्तमुपस्थितं शृणु तत्त्वं प्रवक्ष्यामि ह्यात्मानात्म
परात्मनाम् आकाशस्य यया भेदा त्रिविधो दृश्यते महान् जलाशये महाकाशस्तदवच्छिन्न एव हि प्रतिबिम्बाख्यमपरं दृश्यते त्रिविधं नभः बुद्ध्यवच्छिन्न चैतन्यमेकं पूर्णमथा परम् आभासत्वपरं बिम्ब भूतमेवं त्रिधा चितिः साभासबुद्धः कर्तृत्वमविच्छिन्नो विकारिणी साक्षिण्यारोप्यते भ्रान्त्या जीवत्वं च तथा बुधैः आभासस्तु मृषा बुद्धिरविद्या कार्यमुच्यते अविच्छिन्नं तु तद्ब्रह्म विच्छेदस्तु विकल्पितः अविच्छिन्नस्य पूर्णेन एकत्वं प्रतिपाद्यते तत्त्वमस्यादिवाक्यैश्च साभासस्यायमस्तथा ऐक्यज्ञानं यदोत्पन्नं महावाक्येन चात्मनोः तदा विद्या स्वकार्यैश्च नश्यत्येव न संशयः एतद्विज्ञाय मदभक्तो मदभावायोपपद्यते मदभक्तिविमुखानां हि शास्त्रगर्ते सुमुह्यता न ज्ञानं न च मोक्षः स्यात् तेषां जन्म शतैरपि इदं रहस्यं हृदयं ममात्मनो मयैव साक्षात् कथितं तवानघ मदभक्तिहीनाय सठाय न त्वया दातव्यमैन्द्रादपि राज्यतोऽधिकम् इति श्रीमध्यात्मरामायणे रामहृदयं सम्पूर्णम् श्रीमहादेव उवाच ततो रामः स्वयं प्राह हनुमन्तमुपस्थितं शृणु तत्त्वं प्रवक्ष्यामि यात्मानात्मपरात्मनाम् आकाशस्य यया भेदस्त्रिविधो दृश्यते महाजलाशये महाकाशस्तदवच्छिन्नैव हि प्रतिबिम्बाख्यमपरं दृश्यते त्रिविधं नभः बुद्ध्यवच्छिन्न चैतन्यमेकं पूर्णमथा परम् आभासस्त्वपरं बिम्ब भूतमेवं त्रिधा चितिः साभासबुद्धः कर्तृत्वमविच्छिन्ने विकारिणी साक्षिण्यारोप्यते भ्रान्त्या जीवत्वं च तथा बुधैः आभासस्तु मृषा बुद्धिरविद्या कार्यमुच्यते अविच्छिन्नं तु तद्ब्रह्म विच्छेदस्तु विकल्पितः अविच्छिन्नस्य पूर्णेन एकत्वं प्रतिपाद्यते तत्त्वमस्यादिवाक्यैश्च साभासस्यायमस्तथा ऐक्यज्ञानं यदोत्पन्नं महावाक्येन चात्मनोः तदा विद्या स्वकार्यैश्च नश्यत्येव न संशयः एतद्विज्ञाय मदभक्तो मदभावायोपपद्यते मदभक्तिविमुखानां हि शास्त्रगर्ते सुमुह्यताम् न ज्ञानं न च मोक्षः स्यात् तेषां जन्म शतैरपि इदं रहस्यं हृदयं ममात्मनो मयैव साक्षात् कथितं तवानघ मदभक्तिहीनाय सठाय न त्वया दातव्यमैन्द्रादपि राज्यतोऽधिकम् इति श्रीमध्यात्मरामायणे रामहृदयं सम्पूर्णम् रामहृदयं श्रीमहादेव उवाच ततो रामः स्वयं प्राह हनुमन्तमुपस्थितं शृणु तत्त्वं प्रवक्ष्यामि यात्मानात्मपरात्मनाम् आकाशस्य यया भेदा त्रिविधो दृश्यते महान् जलाशये महाकाशस्तदवच्छिन्न एव हि प्रतिबिम्बाख्यमपरं दृश्यते त्रिविधं नभः बुद्ध्यवच्छिन्न चैतन्यमेकं पूर्णमथा परम् आभासत्
त्वपरं बिम्ब भूतमेवं त्रिधा चितिः साभासबुद्धः कर्तृत्वमविच्छिन्नो विकारिणी साक्षिण्यारोप्यते भ्रान्त्या जीवत्वं च तथा बुधैः आभासस्तु मृषा बुद्धिरविद्या कार्यमुच्यते अविच्छिन्नं तु तद्ब्रह्म विच्छेदस्तु विकल्पितः अविच्छिन्नस्य पूर्णेन एकत्वं प्रतिपाद्यते तत्त्वमस्यादिवाक्यैश्च साभासस्यायमस्तथा ऐक्यज्ञानं यदोत्पन्नं महावाक्येन चात्मनोः तदा विद्या स्वकार्यैश्च नश्यत्येव न संशयः एतद्विज्ञाय मदभक्तो मदभावायोपपद्यते मदभक्तिविमुखानां हि शास्त्रगर्ते सुमुह्यता न ज्ञानं न च मोक्षः स्यात् तेषां जन्म शतैरपि इदं रहस्यं हृदयं ममात्मनो मयैव साक्षात् कथितं तवानघ मद्भक्तिहीनाय सठाय न त्वया दातव्यमैन्द्रादपि राज्यतोऽधिकम् इति श्रीमध्यात्मरामायणे रामहृदयं सम्पूर्णम् श्रीमहादेव उवाच ततो रामः स्वयं प्राह हनुमन्तमुपस्थितं शृणु तत्त्वं प्रवक्ष्यामि यात्मानात्मपरात्मनाम् आकाशस्य यया भेदस्त्रिविधो दृश्यते महाजलाशये महाकाशः सदवच्छिन्नैव हि प्रतिबिम्बाख्यमपरं दृश्यते त्रिविधं नभः बुद्धयवच्छिन्न चैतन्यमेकं पूर्णमथा परम् आभासस्त्वपरं बिम्ब भूतमेवं त्रिधा चितिः साभासबुद्धः कर्तृत्वमविच्छिन्ने विकारिणी साक्षिण्यारोप्यते भ्रान्त्या जीवत्वं च तथा बुधैः आभासस्तु मृषा बुद्धिरविद्या कार्यमुच्यते अविच्छिन्नं तु तद्ब्रह्म विच्छेदस्तु विकल्पितः अविच्छिन्नस्य पूर्णेन एकत्वं प्रतिपाद्यते तत्त्वमस्यादिवाक्यैश्च साभासस्यायमस्तथा ऐक्यज्ञानं यदोत्पन्नं महावाक्येन चात्मनोः तदा विद्या स्वकार्यैश्च नश्यत्येव न संशयः एतद्विज्ञाय मदभक्तो मदभावायोपपद्यते मदभक्तिविमुखानां हि शास्त्रगर्ते सुमुह्यताम् न ज्ञानं न च मोक्षः स्यात् तेषां जन्म शतैरपि इदं रहस्यं हृदयं ममात्मनो मयैव साक्षात् कथितं तवानघ मदभक्तिहीनाय सठाय न त्वया दातव्यमैन्द्रादपि राज्यतोऽधिकम् इति श्रीमध्यात्मरामायणे रामहृदयं सम्पूर्णम् रामहृदयं श्रीमहादेव उवाच ततो रामः स्वयं प्राह हनुमन्तमुपस्थितं शृणु तत्त्वं प्रवक्ष्यामि यात्मानात्मपरात्मनाम् आकाशस्य यया भेदा त्रिविधो दृश्यते महान् जलाशये महाकाशस्तदवच्छिन्नैव हि प्रतिबिम्बाख्यमपरं दृश्यते त्रिविधं नभः बुद्धयवच्छिन्न चैतन्यमेकं पूर्णमथा परम् आभासत्वपरं बिम्ब भूतमेवं त्रिधा चितिः साभासबुद्धः कर्तृत्वमविच्छिन्नो विकारिणी साक्षिण्यारोप्यते भ्रान्त्या जीवत्वं च तथा बुधैः आभासस्तु
भावाभासस्तु मृषा बुद्धिरविद्या कार्यमुच्यते अविच्छिन्नं तु तद् ब्रह्म विच्छेदस्तु विकल्पितः अविच्छिन्नस्य पूर्णेन एकत्वं प्रतिपाद्यते तत्त्वमस्यादिवाक्यैश्च साभासस्यायमस्तथा ऐक्यज्ञानं यदोत्पन्नं महावाक्येन चात्मनोः तदा विद्या स्वकार्यैश्च नश्यत्येव न संशयः एतद्विज्ञाय मदभक्तो मदभावायोपपद्यते मदभक्तिविमुखानां हि शास्त्रगर्ते सुमुह्यता न ज्ञानं न च मोक्षः स्यात् तेषां जन्म शतैरपि इदं रहस्यं हृदयं ममात्मनो मयैव साक्षात् कथितं तवानघ मद्भक्तिहीनाय सठाय न त्वया दातव्यमैन्द्रादपि राज्यतोऽधिकम् इति श्रीमध्यात्मरामायणे रामहृदयं सम्पूर्णम्। श्रीमहादेव उवाच ततो रामः स्वयं प्राह हनुमन्तमुपस्थितं शृणु तत्त्वं प्रवक्ष्यामि यात्मानात्मपरात्मनाम् आकाशस्य यया भेदस्त्रिविधो दृश्यते महाजलाशये महाकाशः सदवच्छिन्नैव हि प्रतिबिम्बाख्यमपरं दृश्यते त्रिविधं नभः बुद्धयवच्छिन्न चैतन्यमेकं पूर्णमथा परम् आभासस्त्वपरं बिम्ब भूतमेवं त्रिधा चितिः साभासबुद्धः कर्तृत्वमविच्छिन्ने विकारिणे साच्छिन्यारोप्यते भ्रान्त्या जीवत्वं च तथा बुधैः आभासस्तु मृषा बुद्धिरविद्या कार्यमुच्यते अविच्छिन्नं तु तद्ब्रह्म विच्छेदस्तु विकल्पितः अविच्छिन्नस्य पूर्णेन एकत्वं प्रतिपाद्यते तत्त्वमस्यादिवाक्यैश्च साभासस्यायमस्तथा ऐक्यज्ञानं यदोत्पन्नं महावाक्येन चात्मनोः तदा विद्या स्वकार्यैश्च नश्यत्येव न संशयः एतद्विज्ञाय मदभक्तो मदभावायोपपद्यते मदभक्तिविमुखानां हि शास्त्रगर्ते सुमुह्यताम् न ज्ञानं न च मोक्षः स्यात् तेषां जन्म शतैरपि इदं रहस्यं हृदयं ममात्मनो मयैव साक्षात् कथितं तवानघ मदभक्तिहीनाय सठाय न त्वया दातव्यमैन्द्रादपि राज्यतोऽधिकम् इति श्रीमध्यात्मरामायणे रामहृदयं सम्पूर्णम्। रामहृदयं श्रीमहादेव उवाच ततो रामः स्वयं प्राह हनुमन्तमुपस्थितं शृणु तत्त्वं प्रवक्ष्यामि यात्मानात्मपरात्मनाम् आकाशस्य यया भेदा त्रिविधो दृश्यते महान् जलाशये महाकाशस्तदवच्छिन्नैव हि प्रतिबिम्बाख्यमपरं दृश्यते त्रिविधं नभः बुद्धयवच्छिन्न चैतन्यमेकं पूर्णमथा परम् आभासत्वपरं बिम्ब भूतमेवं त्रिधा चितिः साभासबुद्धः कर्तृत्वमविच्छिन्नो विकारिणी साक्षिण्यारोप्यते भ्रान्त्या जीवत्वं च तथा बुधैः आभासस्तु मृषा बुद्धिरविद्या कार्यमुच्यते अविच्छिन्नं तु तद्ब्रह्म विच्छेदस्तु विकल्पितः अविच्छिन्नस्य पूर्णेन एकत्वं प्रतिपाद्यते तत्त्वमस्यादिवाक्यैश्च साभासस्यायमस्तथा ऐक्यज्ञानं यदोत्पन्नं महावाक्येन चात्मनोः तदा विद्या स्वकार्यैश्च नश्यत्येव न संशयः एतद्विज्ञाय
मदभक्तो मदभावायुपपद्यते मदभक्ति विमुखानां हि शास्त्रगर्ते सुमुह्यता न ज्ञानं न च मोक्षः स्यात् तेषां जन्म शतैरपि इदं रहस्यं हृदयं ममात्मनो मयैव साक्षात् कथितं तवानघ मद्भक्तिहीनाय शठाय न त्वया दातव्यमैन्द्रादपि राज्यतोऽधिकम् इति श्रीमध्यात्मरामायणे रामहृदयं सम्पूर्णम्। श्रीमहादेव उवाच ततो रामः स्वयं प्राह हनुमन्तमुपस्थितं शृणु तत्त्वं प्रवक्ष्यामि यात्मानात्मपरात्मनाम् आकाशस्य यया भेदस्त्रिविधो दृश्यते महाजलाशये महाकाशः सदवच्छिन्नैव हि प्रतिबिम्बाख्यमपरं दृश्यते त्रिविधं नभः बुद्धयवच्छिन्न चैतन्यमेकं पूर्णमथा परम् आभासस्त्वपरं बिम्ब भूतमेवं त्रिधा चितिः साभाष बुद्धः कर्तृत्वमविच्छिन्ने विकारिणे साक्षिण्यारोप्यते भ्रान्त्या जीवत्वं च तथा बुधैः आभासस्तु मृषा बुद्धिरविद्या कार्यमुच्यते अविच्छिन्नं तु तद्ब्रह्म विच्छेदस्तु विकल्पितः अविच्छिन्नस्य पूर्णेन एकत्वं प्रतिपाद्यते तत्त्वमस्यादिवाक्यैश्च साभासस्याहमस्तथा ऐक्यज्ञानं यदुत्पन्नं महावाक्येन चात्मनो तदा विद्या स्वकार्यैश्च नश्यत्येव न संशयः एतद्विज्ञाय मदभक्तो मदभावायुपपद्यते मदभक्तिविमुखानां हि शास्त्रगर्ते सुमुह्यताम् न ज्ञानं न च मोक्षः स्यात् तेषां जन्म शतैरपि इदं रहस्यं हृदयं ममात्मनो मयैव साक्षात् कथितं तवानघ मदभक्तिहीनाय शठाय न त्वया दातव्यमैन्द्रादपि राज्यतोऽधिकम् इति श्रीमध्यात्मरामायणे रामहृदयं सम्पूर्णम्। रामहृदयं श्रीमहादेव उवाच ततो रामः स्वयं प्राह हनुमन्तमुपस्थितं शृणु तत्त्वं प्रवक्ष्यामि यात्मानात्मपरात्मनाम् आकाशस्य यया भेदा त्रिविधो दृश्यते महान् जलाशये महाकाशस्तदवच्छिन्नैव हि प्रतिबिम्बाख्यमपरं दृश्यते त्रिविधं नभः बुद्धयवच्छिन्न चैतन्यमेकं पूर्णमथा परम् आभासत्वपरं बिम्ब भूतमेवं त्रिधा चितिः साभासबुद्धः कर्तृत्वमविच्छिन्नो विकारिणी साक्षिण्यारोप्यते भ्रान्त्या जीवत्वं च तथा बुधैः आभासस्तु मृषा बुद्धिरविद्या कार्यमुच्यते अविच्छिन्नं तु तद्ब्रह्म विच्छेदस्तु विकल्पितः अविच्छिन्नस्य पूर्णेन एकत्वं प्रतिपाद्यते तत्त्वमस्यादिवाक्यैश्च साभासस्याहमस्तथा ऐक्यज्ञानं यदुत्पन्नं महावाक्येन चात्मनो तदा विद्या स्वकार्यैश्च नश्यत्येव न संशयः एतद्विज्ञाय मदभक्तो मदभावायुपपद्यते मदभक्तिविमुखानां हि शास्त्रगर्ते सुमुह्यता न ज्ञानं न च मोक्षः स्यात् तेषां जन्म शतैरपि इदं रहस्यं हृदयं ममात्मनो मयैव साक्षात् कथितं तवानघ मद्भक्तिहीनाय शठाय न त्वया दातव्यमैन्द्रादपि
महिन्द्रादपि राज्यतोऽधिकम्। इति श्रीमध्यात्मरामायणे रामहृदयं सम्पूर्णम्। श्रीमहादेव उवाच ततो रामः स्वयं प्राह हनुमन्तमुपस्थितं शृणु तत्त्वं प्रवक्ष्यामि आत्मानात्मपरात्मनाम्। आकाशस्य यया भेदस्त्रिविधो दृश्यते महाजलाशये महाकाशः सदवच्छिन्नैव हि प्रतिबिम्बाख्यमपरं दृश्यते त्रिविधं नभः बुद्धयवच्छिन्न चैतन्यमेकं पूर्णमथा परम् आभासस्त्वपरं बिम्ब भूतमेवं त्रिधा चितिः साभाष बुद्धः कर्तृत्वमविच्छिन्ने विकारिणे साक्षिण्यारोप्यते भ्रान्त्या जीवत्वं च तथा बुधैः आभासस्तु मृषा बुद्धिरविद्या कार्यमुच्यते अविच्छिन्नं तु तद् ब्रह्म विच्छेदस्तु विकल्पितः अविच्छिन्नस्य पूर्णेन एकत्वं प्रतिपाद्यते तत्त्वमस्यादिवाक्यैश्च साभासस्यायमस्तथा ऐक्यज्ञानं यदुत्पन्नं महावाक्येन चात्मनो तदा विद्या स्वकार्यैश्च नश्यत्येव न संशयः एतद्विज्ञाय मदभक्तो मदभावायोपपद्यते मदभक्तिविमुखानां हि शास्त्रगरतेषु मुह्यतां न ज्ञानं न च मोक्षः स्यात् तेषां जन्म सतैरपि इदं रहस्यं हृदय ममात्मनो मयैव साक्षात् कथितं तवानघ मदभक्तिहीनाय सठाय न त्वया दातव्यमैन्द्रादपि राज्यतोऽधिकम्। इति श्रीमध्यात्मरामायणे रामहृदयं सम्पूर्णम्। रामहृदयं श्रीमहादेव उवाच ततो रामः स्वयं प्राह हनुमन्तमुपस्थितं शृणु तत्त्वं प्रवक्ष्यामि आत्मानात्मपरात्मनाम्। आकाशस्य यया भेदा त्रिविधो दृश्यते महान् जलाशये महाकाशस्तदवच्छिन्नैव हि प्रतिबिम्बाख्यमपरं दृश्यते त्रिविधं नभः बुद्धयवच्छिन्न चैतन्यमेकं पूर्णमथा परम् आभासत्वपरं बिम्ब भूतमेवं त्रिधा चितिः साभासबुद्धः कर्तृत्वमविच्छिन्नो विकारिणी साक्षिण्यारोप्यते भ्रान्त्या जीवत्वं च तथा बुधैः आभासस्तु मृषा बुद्धिरविद्या कार्यमुच्यते अविच्छिन्नं तु तद् ब्रह्म विच्छेदस्तु विकल्पितः अविच्छिन्नस्य पूर्णेन एकत्वं प्रतिपाद्यते तत्त्वमस्यादिवाक्यैश्च साभासस्यायमस्तथा ऐक्यज्ञानं यदुत्पन्नं महावाक्येन चात्मनो तदा विद्या स्वकार्यैश्च नश्यत्येव न संशयः एतद्विज्ञाय मदभक्तो मदभावायोपपद्यते मदभक्तिविमुखानां हि शास्त्रगरतेषु मुह्यतां न ज्ञानं न च मोक्षः स्यात् तेषां जन्म सतैरपि इदं रहस्यं हृदयं ममात्मनो मयैव साक्षात् कथितं तवानघ मदभक्तिहीनाय सठाय न त्वया दातव्यमैन्द्रादपि राज्यतोऽधिकम्। इति श्रीमध्यात्मरामायणे रामहृदयं सम्पूर्णम्। श्रीमहादेव उवाच ततो रामः स्वयं प्राह हनुमन्तमुपस्थितं शृणु तत्त्वं प्रवक्ष्यामि आत्मानात्मपरात्मनाम्। आकाशस्य यया भेदस्त्रिविधो दृश्यते महाजलाशये महाकाशः सदवच्छिन्नैव हि प्रतिबिम्बाख्यमपरं दृश्यते त्रिविधं नभः बुद्धयवच्छिन्न चैतन्यमेकं पूर्णमथा
तथा परम् आभासस्त्वपरं बिम्ब भूतमेवं त्रिधा चितिः साभाष बुद्धा कर्तृत्व भविच्छिन्ने विकारिणे साच्छिन्यारोप्यते भ्रान्त्या जीवत्वं च तथा बुधैः आभासस्तु मृषा बुद्धिरविद्या कार्यमुच्यते अविच्छिन्नं तु तद् ब्रह्म विच्छेदस्तु विकल्पितः अविच्छिन्नस्य पूर्णेन एकत्वं प्रतिपाद्यते तत्त्वमस्यादिवाक्यैश्च साभासस्यायमस्तथा ऐक्यज्ञानं यदुत्पन्नं महावाक्येन चात्मनो तदा विद्या स्वकार्यैश्च नश्यत्येव न संशयः एतद्विज्ञाय मदभक्तो मदभावायोपपद्यते मदभक्तिविमुखानां हि शास्त्रगरतेषु मुह्यताम् न ज्ञानं न च मोक्षः स्यात् तेषां जन्म सतैरपि इदं रहस्यं हृदय ममात्मनो मयैव साक्षात् कथितं तवानघ मदभक्तिहीनाय सठाय न त्वया दातव्यमैन्द्रादपि राज्यतोऽधिकम् इति श्रीमध्यात्मरामायणे रामहृदयं सम्पूर्णम्।